ारायणा अखिल कुरो भगवन्नमस्ते नारायणीयम् दशकम् एवम् देवचतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वम् खलु सत्यलोकनिलये जातोऽसि दाता स्वयम् यम् संसन्धिरण्यगर्भमखिल त्रैलोक्यजीवात्मकम् यो भूद् स्वीतरजो विकार विगसन्नानासि शिश्रारसह विश्वविसर्गदत्तहृदयक सम्पश्यमान बोधम् खल्वनवाप्य विश्वविषयम् विश्व चिन्ताकुलस्तस्ति वान् तावत् त्वम् जगताम् पते तप तपेत्येवम् हि वै वाणी मेनव शिश्रवश्रु विसुखाम् कुर्वम् तव प्रेरणाम् कोऽसौ मामवदत् जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीचिदवदा पाख्यातमुत्पश्यता दिव्यम्बश्च सहस्रमात तपसा तेन त्वमाराधिदः तस्मै दश्चिदवानसि स्वनिलयम् वैकुण्डमेकाल्बुधम् माया यत्र कदापि नो विकुरुदे बाधे जगल्भ्यो बहिः शोगक्रोधविमोघसाध्वसमुखाः भावास्तु दूरम् गताः सान्द्रानन्दचरीच यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विपाविधम् विजयते वैकुण्ठरूपम् विभो यस्मिन्नाम चतुर्बुचाः हरिमणीश्यामा वदातद्विषो राजद्विमानालयाः भक्तिप्राप्त तदा विधोन्नतपदाः दिव्यन्दिव्या जनाः वैकुण्डरूपं जयेद् नाना दिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्य गात्रलतया विद्योतिताशान्दरा तुल्पादाम्बुजसौरभैगकुदुकाद् लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय विद्युविभवम् तत्ते पदं देहि मे तत्रैवम् प्रतिदर्शिदे निजपदे रत्नासन्याध्यासिदम् बाष्वल्कोडिलसत्किरीडकडकाद्या कल्पति प्राकृती श्रीवल्साङ्गिदमात्तकौस्तुभमणि छायारुणं कारणम् विश्वेषाम् तव रूपमैश्च तत्ते विभो भातु मे कालाम्बोधकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदार प्रसन्नाननम् राजल्कम्बुगदारि पङ्गजदर श्रीमल्भुजामण्डलम् षष्ठु तुष्टिकरम् बभुस्तबविवो मद्रोगमुद्वासयेद् दृष्ट्वा सम्मृदसम्भ्रमकमलभूः तुल्पादपादोरुहे हर्षावेशवशम्बदो निपदिदः प्रीत्या कृदाती बमल् जानासेवमनीषिदम् मम विभो ज्ञानम् तदापादय द्वैदादैदबल् स्वरूप परमित्या चष्टतम् त्वाम्बे आताम्रे चरणे विनम्रमदतम् हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिः बद्धोऽपि सञ्जायते इत्याभाष्यगरम् प्रदोषनितराम् तच्चित्तगूढस्वयम् सृष्टौ तम् समुदैरय स भगवन् उल्लासयोल्लागताम् नारायणा अखिलगुरो भगवन्नमस्ते